मरुतः कृष्णिमातरः शुभञ्जावानो विदते गोजकमयः अग्निजुह्वा मनवः सुदत्तसो विश्वे देवा अवसागमन्य मदरङ्गर्णेभिर्णुयामदेव भद्रं पश्येमाक्षभिर्यत्राः तिरैरङ्गैस्तुष्टुवागुंसस्तनो बिभ्यसे महि देवहितं जदायुः शतमिन्दु शरदो अन्ति देव सत्राजसन्तनूनां पुत्रासो तत्र पितरो भवन्ति मानो पद्यारीर्गतायुगन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः पितृ देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जानित्वं शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ततो यतः समीयसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे अजो मम आहमजानि कथमत्वमजासि कथं वा अम्बे अम्बिके बालिके नमः नयति कस्तनागतकरासवकां काम्बीलवासि।